श्रीगणेशाय नमः। अथ श्री गणेशाष्टोत्तर शतनाम स्तोत्र। ॐ विघ्नेशो विश्ववरदो विश्वचक्षुर्जगत्पतिः हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः सर्वज्ञः सर्वगः शान्तो गजास्यो विगतज्वरः विश्वमूर्तिः अमेयात्मा विश्वाधारः सनातनः सामगानप्रियो मन्त्री सत्त्वाधारः सुराधिपः समस्तसाक्षी निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः नियतो निर्मलः पुण्य कामदः कान्तिदः कविः कामरूपी कामवेशो कमलाक्षः कलाधरः सुमुखः सर्वदः शुद्धो मूषिकाधिपवाहनः दीर्घतुण्डघनुः श्रीमान् अनन्तो मोहवर्जितः वक्रतुण्डः शूर्पकर्णो परमं पावनेश्वरः योगीशो योगवन्द्याङ्घ्रि रुमाजनुरयापहः एकदन्तो महाग्रीवः शरण्यः सिद्धसेवितः सिद्धिदः करुणासिन्धुः भगवान् भव्यविग्रहः विकटः कपिलो ढुण्डिः उग्रो भीमोदरः शुभः गणाध्यक्षो गणाराध्यो गणेशो गणनायकः ज्योतिः स्वरूपो भूतात्मा धूमकेतुरनाकुलः कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः नागोपवीति दुर्धर्षो बालदूर्वाङ्कुरप्रियः भालचन्द्रो विश्वधामा शिवपुत्रो विनायकः लीलावलम्बितवपुः पूर्णः परमसुन्दरः विघ्नान्धकारमार्ताण्डो विघ्नारण्यदवानलः सिन्धूरवदनो नित्यः प्रभुः प्रथमपूजितः शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः रत्नसिंहासनासीनो मणिकुण्डलमण्डितः भक्तकल्याणदोमेयः कल्याणगुणसंश्रयः। एतानि दिव्यनामानि गणेशस्य महात्मनः पठनीयानि यत्नेन सर्वथा सर्वदेहिभिः। नाम्नाम् एकैकमेतेषां सर्वसिद्धिप्रदायकं श्रीगणेशार्पणमस्तु। ॐ विघ्नेशो विश्ववरदो विश्वचक्षुर्जगत्पतिः हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः सर्वज्ञः सर्वगः शान्तो गजास्यो विगतज्वरः विश्वमूर्तिः अमेयात्मा विश्वाधारः सनातनः सामगानप्रियो मन्त्री सत्त्वाधारः सुराधिपः समस्तसाक्षी निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः नियतो निर्मलः पुण्य कामदः कान्तिदः कविः कामरूपी कामवेशो कमलाक्षः कलाधरः सुमुखः सर्वदः शुद्धो मूषिकाधिपवाहनः दीर्घतुण्डघनुः श्रीमान् अनन्तो मोहवर्जितः वक्रतुण्डः शूर्पकर्णो परमं पावनेश्वरः योगीशो योगवन्द्याङ्घ्रि रुमाजनुरयापहः एकदन्तो महाग्रीवः शरण्यः सिद्धसेवितः सिद्धिदः करुणासिन्धुः भगवान् भव्यविग्रहः विकटः कपिलो ढुण्डिः उग्रो भीमोदरः शुभः गणाध्यक्षो गणाराध्यो गणेशो गणनायकः। ज्योतिः स्वरूपो भूतात्मा धूमकेतुरनाकुलः। कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः। नागोपवीति दुर्धर्षो बालदूर्वाङ्कुरप्रियः। भालचन्द्रो विश्वधामा शिवपुत्रो विनायकः। लीलावलम्बितवपुः पूर्णः परमसुन्दरः। विघ्नान्धकारमार्ताण्डो विघ्नारण्यदवानलः। सिन्धूरवदनो नित्यः प्रभुः प्रथमपूजितः। शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः। रत्नसिंहासनासीनो मणिकुण्डलमण्डितः। भक्तकल्याणदोमेयः कल्याणगुणसंश्रयः। एतानि दिव्यनामानि गणेशस्य महात्मनः पठनीयानि यत्नेन सर्वथा सर्वदेहिभिः। नाम्नाम् एकैकमेतेषां सर्वसिद्धिप्रदायकं श्रीगणेशार्पणमस्तु। ॐ विघ्नेशो विश्ववरदो विश्वचक्षुर्जगत्पतिः। हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः। सर्वज्ञः सर्वगः शान्तो गजास्यो विगतज्वरः। विश्वमूर्तिः अमेयात्मा विश्वाधारः सनातनः। सामगानप्रियो मन्त्री सत्त्वाधारः सुराधिपः। समस्तसाक्षी निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः। नियतो निर्मलः पुण्य कामदः कान्तिदः कविः। कामरूपी कामवेशो कमलाक्षः कलाधरः। सुमुखः सर्वदः शुद्धो मूषिकाधिपवाहनः। दीर्घतुण्डघनुः श्रीमान् अनन्तो मोहवर्जितः। वक्रतुण्डः शूर्पकर्णो परमं पावनेश्वरः। योगीशो योगवन्द्याङ्घ्रि रुमाजनुरयापहः। एकदन्तो महाग्रीवः शरण्यः सिद्धसेवितः। सिद्धिदः करुणासिन्धुः भगवान् भव्यविग्रहः। विकटः कपिलो ढुण्डिः उग्रो भीमोदरः शुभः। गणाध्यक्षो गणाराध्यो गणेशो गणनायकः। ज्योतिः स्वरूपो भूतात्मा धूमकेतुरनाकुलः। कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः। नागोपवीति दुर्धर्षो बालदूर्वाङ्कुरप्रियः। भालचन्द्रो विश्वधामा शिवपुत्रो विनायकः। लीलावलम्बितवपुः पूर्णः परमसुन्दरः। विघ्नान्धकारमार्ताण्डो विघ्नारण्यदवानलः। सिन्धूरवदनो नित्यः प्रभुः प्रथमपूजितः। शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः। रत्नसिंहासनासीनो मणिकुण्डलमण्डितः। भक्तकल्याणदोमेयः कल्याणगुणसंश्रयः। एतानि दिव्यनामानि गणेशस्य महात्मनः पठनीयानि यत्नेन सर्वथा सर्वदेहिभिः। नाम्नाम् एकैकमेतेषां सर्वसिद्धिप्रदायकं श्रीगणेशार्पणमस्तु। ॐ विघ्नेशो विश्ववरदो विश्वचक्षुर्जगत्पतिः। हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः। सर्वज्ञः सर्वगः शान्तो गजास्यो विगतज्वरः। विश्वमूर्तिः अमेयात्मा विश्वाधारः सनातनः। सामगानप्रियो मन्त्री सत्त्वाधारः सुराधिपः। समस्तसाक्षी निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः। नियतो निर्मलः पुण्य कामदः कान्तिदः कविः। कामरूपी कामवेशो कमलाक्षः कलाधरः। सुमुखः सर्वदः शुद्धो मूषिकाधिपवाहनः। दीर्घतुण्डघनुः श्रीमान् अनन्तो मोहवर्जितः। वक्रतुण्डः शूर्पकर्णो परमं पावनेश्वरः। योगीशो योगवन्द्याङ्घ्रि रुमाजनुरयापहः। एकदन्तो महाग्रीवः शरण्यः सिद्धसेवितः। सिद्धिदः करुणासिन्धुः भगवान् भव्यविग्रहः। विकटः कपिलो ढुण्डिः उग्रो भीमोदरः शुभः। गणाध्यक्षो गणाराध्यो गणेशो गणनायकः। ज्योतिः स्वरूपो भूतात्मा धूमकेतुरनाकुलः। कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः। नागोपवीति दुर्धर्षो बालदूर्वाङ्कुरप्रियः। भालचन्द्रो विश्वधामा शिवपुत्रो विनायकः। लीलावलम्बितवपुः पूर्णः परमसुन्दरः। विघ्नान्धकारमार्ताण्डो विघ्नारण्यदवानलः। सिन्धूरवदनो नित्यः प्रभुः प्रथमपूजितः। शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः। रत्नसिंहासनासीनो मणिकुण्डलमण्डितः। भक्तकल्याणदोमेयः कल्याणगुणसंश्रयः। एतानि दिव्यनामानि गणेशस्य महात्मनः पठनीयानि यत्नेन सर्वथा सर्वदेहिभिः। नाम्नाम् एकैकमेतेषां सर्वसिद्धिप्रदायकं श्रीगणेशार्पणमस्तु। ॐ विघ्नेशो विश्ववरदो विश्वचक्षुर्जगत्पतिः। हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः। सर्वज्ञः सर्वगः शान्तो गजास्यो विगतज्वरः। विश्वमूर्तिः अमेयात्मा विश्वाधारः सनातनः। सामगानप्रियो मन्त्री सत्त्वाधारः सुराधिपः। समस्तसाक्षी निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः। नियतो निर्मलः पुण्य कामदः कान्तिदः कविः। कामरूपी कामवेशो कमलाक्षः कलाधरः। सुमुखः सर्वदः शुद्धो मूषिकाधिपवाहनः। दीर्घतुण्डघनुः श्रीमान् अनन्तो मोहवर्जितः। वक्रतुण्डः शूर्पकर्णो परमं पावनेश्वरः। योगीशो योगवन्द्याङ्घ्रि रुमाजनुरयापहः। एकदन्तो महाग्रीवः शरण्यः सिद्धसेवितः। सिद्धिदः करुणासिन्धुः भगवान् भव्यविग्रहः। विकटः कपिलो ढुण्डिः उग्रो भीमोदरः शुभः। गणाध्यक्षो गणाराध्यो गणेशो गणनायकः। ज्योतिः स्वरूपो भूतात्मा धूमकेतुरनाकुलः। कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः। नागोपवीति दुर्धर्षो बालदूर्वाङ्कुरप्रियः। भालचन्द्रो विश्वधामा शिवपुत्रो विनायकः। लीलावलम्बितवपुः पूर्णः परमसुन्दरः। विघ्नान्धकारमार्ताण्डो विघ्नारण्यदवानलः। सिन्धूरवदनो नित्यः प्रभुः प्रथमपूजितः। शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः। रत्नसिंहासनासीनो मणिकुण्डलमण्डितः। भक्तकल्याणदो मेयः कल्याणगुणसंश्रयः। एतानि दिव्यनामानि गणेशस्य महात्मनः। पठनीयानि यत्नेन सर्वथा सर्वदेहिभिः। नाम्नाम् एकैकमेतेषां सर्वसिद्धिप्रदायकं श्रीगणेशार्पणमस्तु। ॐ विघ्नेशो विश्ववरदो विश्वचक्षुर्जगत्पतिः। हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः। सर्वज्ञः सर्वगः शान्तो गजास्यो विगतज्वरः। विश्वमूर्तिः अमेयात्मा विश्वाधारः सनातनः। सामगानप्रियो मन्त्री सत्त्वाधारः सुराधिपः। समस्तसाक्षी निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः। नियतो निर्मलः पुण्य कामदः कान्तिदः कविः। कामरूपी कामवेशो कमलाक्षः कलाधरः। सुमुखः सर्वदः शुद्धो मूषिकाधिपवाहनः। दीर्घतुण्डघनुः श्रीमान् अनन्तो मोहवर्जितः। वक्रतुण्डः शूर्पकर्णो परमं पावनेश्वरः। योगीशो योगवन्द्याङ्घ्रि रुमाजनुरयापहः। एकदन्तो महाग्रीवः शरण्यः सिद्धसेवितः। सिद्धिदः करुणासिन्धुः भगवान् भव्यविग्रहः। विकटः कपिलो ढुण्डिः उग्रो भीमोदरः शुभः। गणाध्यक्षो गणाराध्यो गणेशो गणनायकः। ज्योतिः स्वरूपो भूतात्मा धूमकेतुरनाकुलः। कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः। नागोपवीति दुर्धर्षो बालदूर्वाङ्कुरप्रियः। भालचन्द्रो विश्वधामा शिवपुत्रो विनायकः। लीलावलम्बितवपुः पूर्णः परमसुन्दरः। विघ्नान्धकारमार्ताण्डो विघ्नारण्यदवानलः। सिन्धूरवदनो नित्यः प्रभुः प्रथमपूजितः। शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः। रत्नसिंहासनासीनो मणिकुण्डलमण्डितः। भक्तकल्याणदो मेयः कल्याणगुणसंश्रयः। एतानि दिव्यनामानि गणेशस्य महात्मनः। पठनीयानि यत्नेन सर्वथा सर्वदेहिभिः। नाम्नाम् एकैकमेतेषां सर्वसिद्धिप्रदायकं श्रीगणेशार्पणमस्तु। ॐ विघ्नेशो विश्ववरदो विश्वचक्षुर्जगत्पतिः। हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः। सर्वज्ञः सर्वगः शान्तो गजास्यो विगतज्वरः। विश्वमूर्तिः अमेयात्मा विश्वाधारः सनातनः। सामगानप्रियो मन्त्री सत्त्वाधारः सुराधिपः। समस्तसाक्षी निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः। नियतो निर्मलः पुण्य कामदः कान्तिदः कविः। कामरूपी कामवेशो कमलाक्षः कलाधरः। सुमुखः सर्वदः शुद्धो मूषिकाधिपवाहनः। दीर्घतुण्डघनुः श्रीमान् अनन्तो मोहवर्जितः। वक्रतुण्डः शूर्पकर्णो परमं पावनेश्वरः। योगीशो योगवन्द्याङ्घ्रि रुमाजनुरयापहः। एकदन्तो महाग्रीवः शरण्यः सिद्धसेवितः। सिद्धिदः करुणासिन्धुः भगवान् भव्यविग्रहः। विकटः कपिलो ढुण्डिः उग्रो भीमोदरः शुभः। गणाध्यक्षो गणाराध्यो गणेशो गणनायकः। ज्योतिः स्वरूपो भूतात्मा धूमकेतुरनाकुलः। कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः। नागोपवीति दुर्धर्षो बालदूर्वाङ्कुरप्रियः। भालचन्द्रो विश्वधामा शिवपुत्रो विनायकः। लीलावलम्बितवपुः पूर्णः परमसुन्दरः। विघ्नान्धकारमार्ताण्डो विघ्नारण्यदवानलः। सिन्धूरवदनो नित्यः प्रभुः प्रथमपूजितः। शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः। रत्नसिंहासनासीनो मणिकुण्डलमण्डितः। भक्तकल्याणदो मेयः कल्याणगुणसंश्रयः। एतानि दिव्यनामानि गणेशस्य महात्मनः पठनीयानि यत्नेन सर्वथा सर्वदेहिभिः। नाम्नाम् एकैकमेतेषां सर्वसिद्धिप्रदायकं श्रीगणेशार्पणमस्तु। ॐ विघ्नेशो विश्ववरदो विश्वचक्षुर्जगत्पतिः। हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः। सर्वज्ञः सर्वगः शान्तो गजास्यो विगतज्वरः। विश्वमूर्तिः अमेयात्मा विश्वाधारः सनातनः। सामगानप्रियो मन्त्री सत्त्वाधारः सुराधिपः। समस्तसाक्षी निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः। नियतो निर्मलः पुण्य कामदः कान्तिदः कविः। कामरूपी कामवेशो कमलाक्षः कलाधरः। सुमुखः सर्वदः शुद्धो मूषिकाधिपवाहनः। दीर्घतुण्डघनुः श्रीमान् अनन्तो मोहवर्जितः। वक्रतुण्डः शूर्पकर्णो परमं पावनेश्वरः। योगीशो योगवन्द्याङ्घ्रि रुमाजनुरयापहः। एकदन्तो महाग्रीवः शरण्यः सिद्धसेवितः। सिद्धिदः करुणासिन्धुः भगवान् भव्यविग्रहः। विकटः कपिलो ढुण्डिः उग्रो भीमोदरः शुभः। गणाध्यक्षो गणाराध्यो गणेशो गणनायकः। ज्योतिः स्वरूपो भूतात्मा धूमकेतुरनाकुलः। कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः। नागोपवीति दुर्धर्षो बालदूर्वाङ्कुरप्रियः। भालचन्द्रो विश्वधामा शिवपुत्रो विनायकः। लीलावलम्बितवपुः पूर्णः परमसुन्दरः। विघ्नान्धकारमार्ताण्डो विघ्नारण्यदवानलः। सिन्धूरवदनो नित्यः प्रभुः प्रथमपूजितः। शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः। रत्नसिंहासनासीनो मणिकुण्डलमण्डितः। भक्तकल्याणदो मेयः कल्याणगुणसंश्रयः। एतानि दिव्यनामानि गणेशस्य महात्मनः पठनीयानि यत्नेन सर्वथा सर्वदेहिभिः। नाम्नाम् एकैकमेतेषां सर्वसिद्धिप्रदायकं श्रीगणेशार्पणमस्तु। ॐ विघ्नेशो विश्ववरदो विश्वचक्षुर्जगत्पतिः हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः। सर्वज्ञः सर्वगः शान्तो गजास्यो विगतज्वरः। विश्वमूर्तिः अमेयात्मा विश्वाधारः सनातनः। सामगानप्रियो मन्त्री सत्त्वाधारः सुराधिपः। समस्तसाक्षी निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः। नियतो निर्मलः पुण्य कामदः कान्तिदः कविः। कामरूपी कामवेशो कमलाक्षः कलाधरः। सुमुखः सर्वदः शुद्धो मूषिकाधिपवाहनः। दीर्घतुण्डघनुः श्रीमान् अनन्तो मोहवर्जितः। वक्रतुण्डः शूर्पकर्णो परमं पावनेश्वरः। योगीशो योगवन्द्याङ्घ्रि रुमाजनुरयापहः। एकदन्तो महाग्रीवः शरण्यः सिद्धसेवितः। सिद्धिदः करुणासिन्धुः भगवान् भव्यविग्रहः। विकटः कपिलो ढुण्डिः उग्रो भीमोदरः शुभः। गणाध्यक्षो गणाराध्यो गणेशो गणनायकः। ज्योतिः स्वरूपो भूतात्मा धूमकेतुरनाकुलः। कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः। नागोपवीति दुर्धर्षो बालदूर्वाङ्कुरप्रियः। भालचन्द्रो विश्वधामा शिवपुत्रो विनायकः। लीलावलम्बितवपुः पूर्णः परमसुन्दरः। विघ्नान्धकारमार्ताण्डो विघ्नारण्यदवानलः। सिन्धूरवदनो नित्यः प्रभुः प्रथमपूजितः। शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः। रत्नसिंहासनासीनो मणिकुण्डलमण्डितः। भक्तकल्याणदो मेयः कल्याणगुणसंश्रयः। एतानि दिव्यनामानि गणेशस्य महात्मनः पठनीयानि यत्नेन सर्वथा सर्वदेहिभिः। नाम्नाम् एकैकमेतेषां सर्वसिद्धिप्रदायकं श्रीगणेशार्पणमस्तु। ॐ विघ्नेशो विश्ववरदो विश्वचक्षुर्जगत्पतिः हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः। सर्वज्ञः सर्वगः शान्तो गजास्यो विगतज्वरः। विश्वमूर्तिः अमेयात्मा विश्वाधारः सनातनः। सामगानप्रियो मन्त्री सत्त्वाधारः सुराधिपः। समस्तसाक्षी निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः। नियतो निर्मलः पुण्य कामदः कान्तिदः कविः। कामरूपी कामवेशो कमलाक्षः कलाधरः। सुमुखः सर्वदः शुद्धो मूषिकाधिपवाहनः। दीर्घतुण्डघनुः श्रीमान् अनन्तो मोहवर्जितः। वक्रतुण्डः शूर्पकर्णो परमं पावनेश्वरः। योगीशो योगवन्द्याङ्घ्रि रुमाजनुरयापहः। एकदन्तो महाग्रीवः शरण्यः सिद्धसेवितः। सिद्धिदः करुणासिन्धुः भगवान् भव्यविग्रहः। विकटः कपिलो ढुण्डिः उग्रो भीमोदरः शुभः। गणाध्यक्षो गणाराध्यो गणेशो गणनायकः। ज्योतिः स्वरूपो भूतात्मा धूमकेतुरनाकुलः। कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः। नागोपवीति दुर्धर्षो बालदूर्वाङ्कुरप्रियः। भालचन्द्रो विश्वधामा शिवपुत्रो विनायकः। लीलावलम्बितवपुः पूर्णः परमसुन्दरः। विघ्नान्धकारमार्ताण्डो विघ्नारण्यदवानलः। सिन्धूरवदनो नित्यः प्रभुः प्रथमपूजितः। शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः। रत्नसिंहासनासीनो मणिकुण्डलमण्डितः। भक्तकल्याणदो मेयः कल्याणगुणसंश्रयः। एतानि दिव्यनामानि गणेशस्य महात्मनः पठनीयानि यत्नेन सर्वथा सर्वदेहिभिः। नाम्नाम् एकैकमेतेषां सर्वसिद्धिप्रदायकं श्रीगणेशार्पणमस्तु। ॐ विघ्नेशो विश्ववरदो विश्वचक्षुर्जगत्पतिः। हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः। सर्वज्ञः सर्वगः शान्तो गजास्यो विगतज्वरः। विश्वमूर्तिः अमेयात्मा विश्वाधारः सनातनः। सामगानप्रियो मन्त्री सत्त्वाधारः सुराधिपः। समस्तसाक्षी निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः। नियतो निर्मलः पुण्य कामदः कान्तिदः कविः। कामरूपी कामवेशो कमलाक्षः कलाधरः। सुमुखः सर्वदः शुद्धो मूषिकाधिपवाहनः। दीर्घतुण्डघनुः श्रीमान् अनन्तो मोहवर्जितः। वक्रतुण्डः शूर्पकर्णो परमं पावनेश्वरः। योगीशो योगवन्द्याङ्घ्रि रुमाजनुरयापहः। एकदन्तो महाग्रीवः शरण्यः सिद्धसेवितः। सिद्धिदः करुणासिन्धुः भगवान् भव्यविग्रहः। विकटः कपिलो ढुण्डिः उग्रो भीमोदरः शुभः। गणाध्यक्षो गणाराध्यो गणेशो गणनायकः। ज्योतिः स्वरूपो भूतात्मा धूमकेतुरनाकुलः। कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः। नागोपवीति दुर्धर्षो बालदूर्वाङ्कुरप्रियः। भालचन्द्रो विश्वधामा शिवपुत्रो विनायकः। लीलावलम्बितवपुः पूर्णः परमसुन्दरः। विघ्नान्धकारमार्ताण्डो विघ्नारण्यदवानलः। सिन्धूरवदनो नित्यः प्रभुः प्रथमपूजितः। शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः। रत्नसिंहासनासीनो मणिकुण्डलमण्डितः। भक्तकल्याणदो मेयः कल्याणगुणसंश्रयः। एतानि दिव्यनामानि गणेशस्य महात्मनः पठनीयानि यत्नेन सर्वथा सर्वदेहिभिः। नाम्नाम् एकैकमेतेषां सर्वसिद्धिप्रदायकं। श्रीगणेशार्पणमस्तु।